ॐ ऐं ह्रीं श्रीं ऐं क्लूं ऐं नमो भगवती वार्तालि वार्ताली वाराहि वाराहि वराहमुखि वराहमुखि अन्दे अन्दे नमः वृन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहि मोहिनि नमः स्तम्भे स्तम्भि नमः सर्वदृष्टप्रदुष्टानाम् सर्वेषां सर्ववक्षितः चक्षुर्मुखकति जित्वा तम्बरं तुरुकुरु श्रीग्रं वश्यन्तुरुकुरु ऐं ग्लों ठः टः ठः ठः हस्त्राय पट् स्वाहा ॐ ऐं ह्रीं श्रीं ऐं क्लों ऐं नमो भगवती वार्ता वराहमुखी अन्दे अन्दि नमः वृन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहि मोहिनि नमः स्तम्भे स्तम्भि नमकां सर्वदृष्टप्रदुष्टानां सर्वेषां सर्ववक्सितः चक्षुर्मुखकटिजिह्वा तं वनं कुरु कुरु श्रीग्रं वश्यं तुरु कुरु ऐं ग्लों टह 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 ठः हस्त्राय फट् स्वाहा ॐ ऐं ह्रीं श्रीं ऐं लों ऐं नमो भगवती वार्तालि वार्ताली वाराहि वाराहि वराहमुखि वराहमुखी अन्दे अन्दे नमः वृन्दे रुन्दिनि नमः जम्बे जम् सर्वदृष्टप्रदुष्टानां सर्वेषां सर्ववक्सितः चक्षुर्मुखकति जिह्वा तम्बनं तुरुकुरु श्रीग्रं वश्यं तुरुकुरु ऐं ग्लों ठः टः ठह ठः हस्त्राय पट् स्वाहा ॐ ऐं ह्रीं श्रीं ऐं ग्लों ऐं नमो भगवती वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्दे अन्दि नमः वृन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहि मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदृष्टप्रदुष्टानां सर्वेषां सर्ववक्सितः चक्षुर्मुखकति जित्वा तम् वनं कुरुकुरु श्रीग्रम्वश्यं तुरुगुरु ऐं ग्लों ठह टह ठह ठः हस्त्राय पट् स्वाहा ॐ ऐं ह्रीं श्रीं ऐं लों ऐं नमो भगवती वार्तालि वार्ताली वाराहि वाराहि वराहमुखि वारा वराहमुखि अन्दे अन्दे नमः वृन्देरुन्दिनी नमः जम्बे जम्ब सर्वदृष्टप्रदुष्टानां सर्वेषां सर्ववक्सितः चक्षुर्मुखकटिजिह्वा तम्बनं तुर्गुरु श्रीग्रम् वश्यन्तुर्गुरु ऐं ग्लों ठः टः टः ठः हुँ हस्त्राय पट् स्वाहा ॐ ऐं ह्रीं श्रीं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्दे अन्दे नमः वृन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भि नमः सर्वदृष्टप्रदुष्टानां सर्वेषां सर्ववक्सितः चक्षुर्मुखकति जित्वा तं वनं कुरु शीघ्रं वश्यं तुरु कुरु ऐं ग्लों टः टह ठह ठः हस्त्राय फट् स्वाहा ॐ ऐं ह्रीं श्रीं ऐं ग्लों ऐं नमो भगवती वार्तालि वार्ताली वाराहि वाराहि वराहमुखि वराहमुखि स्तम्भे स्तम्भिमः सर्वदृष्टप्रदुष्टानां सर्वेषां सर्ववक्षितः चक्षुर्मुखगति जिह्वा स्तम्बलं तुरुकुरु श्रीग्रं वश्यं तुरुकुरु ऐं ग्लों ठः टः ठह ठः हस्त्राय पट् स्वाहा ॐ ऐं ह्रीं श्रीं ऐं ग्लों ऐं नमो भगवती वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्दे अन्दे नमः वृन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भि नमः सर्वदृष्टप्रदुष्टानाम् सर्वेषाम् सर्ववसितः सक्षुर्मुखकति स्तम्बनं तुरुकुरु श्रीग्रं वश्यं तुरुकुरु ऐं ग्लों ठः टः ठह ठः हस्त्राय फट् स्वाहा ॐ ऐं ह्रीं श्रीं ऐं रों ऐं नमो भगवती वार्तालि वार्ताली वाराहि वाराहि वराहमुखि वराहमुखि अन्दे अन्दे नमः विन्दे जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भि नमः सर्वदृष्टप्रदुष्टानां सर्वेषां सर्ववक्सितः सक्षुर्मुखकति जित्वा स्तम्बनं तुरु कुरु शीघ्रं वश्यन्तुरु कुरु ऐं ओं ठः टः ठह ठः हस्त्राय पट् स्वाहा ॐ ऐं ह्रीं भगवती वार्ताली वार्ताली वाराहि वाराहि वराहमुखि वराहमुखि अन्दे अन् सर्वदृष्टप्रदुष्टानां सर्वेषां सर्ववक्सितः सक्षुर्मुखकति जिह्वा तं तु कुरु श्रीग्रं वश्यन्तु कुरु ऐं ग्लों ठह टः ठहठः हस्त्राय पट् स्वाहा ॐ ऐं ह्रीं श्रीं ऐं ग्लों ऐं नमो भगवती वार्तालि वार्ताली वाराहि वारा अन्दे अन्दे नमः बृन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्बे स्तम्बिनि नमः सर्वदृष्टप्रदुष्टानां सर्वेषां सर्ववसितः सक्षुर्मुखकति जिह्वा तं वनं तु कुरु शीघ्रं वश्यं तु कुरु ऐं गो टह टह ठः हस्त्राय पट् स्वाहा